ओं नमो भगवते धर्माय आत्मविशोधनाय नम इति अहो विचित्रं भगवद्विचेष्टितं स्घ्रन्तं जनोऽयं हि मिषन्न पश्यति ध्यायन्न सद्यर्हि विकर्मसेवितं निहृत्य पुत्रं वितरं जिजीविषति वदन्ति विश्वं कवयस्मनश्वरं पश्यन्ति चाध्यात्मविदो विपश्चितः तथापि मुह्यन्ति दवादमायया सुविस्मितं कृत्यमदं नतोऽस्मितं विश्वोद्भवस्थाननिरोधकर्मते हि अकर्तुः अङ्गीकृतमपि अपावृतः युक्तं न चित्रं द्वैकार्यकारणे सर्वात्मनि व्यतिरिक्तेत वस्तुतः वेदान्युगान्ते तमसा तिरस्कृताने रसातलाद्यो निर्तुरङ्गविग्रहः वृत्त्यादिदेवै कवयेऽभियादते तस्मै नमस्ते अवितथे हिताय इति हरिवर्षे च अपि भगवन् नरहरिरूपेण आस्ते तद्रूपग्रहणनिमित्तम् उत्तरत्राभिधास्ये तद्दयितं रूपं महापुरुषगुणबाधनो महाभागवतो दैत्यदानवकुलतीर्थीकरणशीलातरितप्रह्लादो व्यवधान अनन्यभक्तियोगेन सह तत्वर्षपुरुषैः उपास्ते इदं चोदाहरतीः ओं नमो भगवते नरसिंहाय नमस्तेदस्तेदसे आविराविर्भव वज्रनख वज्रदंष्ट्रकर्माशयाने रन्धय तमोग्रसग्रस ओं स्वाहा अभयम् अभयम् आत्मनि भूयिष्ठोक्ष्रौं सस्यस्तु विश्वस्य कलप्रसीदतां ध्यायन्तु भूतानि शिवं मिथोदिया मनश्च भद्रं वदता तदोक्षते आवेश्यतां नो मतिरप्यहेतुकीमाकारदारात्मज वित्तबन्धुषुनङ्गो यदि स्यात् भगवत्प्रिये प्रतियेषुणः यः प्राणवृत्त्या प्रतिष्ठात्मवाने सिद्ध्यत्यदूरान् न तथेन्द्रियप्रियः यत्सङ्गलब्धं निजवीर्यवैभवं तीर्थं मुहस्सं स्पृशतां हि मानसं हरन्त्यदोऽन्तः श्रुतिभिः गतोऽङ्गदं को वै न सेवेत मुकुन्दविक्रमम् यस्यास्ति भक्तिः भगवत्यकिञ्चना सर्वैः गुणैस्तत्र समासते दुराः हरावभक्तस्य गतो महद्गुणा मनोरथेना सदिधावतो बहिः हरिः साक्षात् भगवन् शरीरिणाम् आत्माधकानामिव तोयमीप्सितं हित्वा महास्तं यत् सत्यते गृहे तदा महत्त्वं विसा दम्पतीनां तस्मात्रतो रागविषादमन्युः मानस्पृहा भयदैन्यादिमूलं हित्वा गृहं संसृतचक्रवालं नृसिंहपादं भजता कुतो भयमिति केतुमादेऽपि भगवान् कामदेवस्वरूपेण लक्ष्म्याः प्रियचिकीर्षया प्रजापतेः दुहितॄणां पुत्राणां तत्वर्षवतीनां मृडायुषाहोरात्रबलसङ्ख्यानानां यासां गर्भा महापुरुषमहास्त्रतेजसोत्वेजित मनसां विध्वस्तां यसवः संवत्सरान्ते विनिपतन्तीः अतीव सुललितगतिविलासविलसते रुचिरहासव हासलेशावलोकलीलया किञ्चित् उत्तंवितसुन्दरभ्रूमण्डलसुभगवते अनारविन्दश्रिया रमां रमयन् इन्द्रियाणि रमयते तद्भगवतो मायामयं रूपं रमसमाधियोगेन रमादेवी संवत्सरस्य रात्रिषु प्रजापतेः दुहितृभिः उपेताः सु च तद्भर्तृभिः उपास्ते इदं चोदाहरति ॐ ह्रां ह्रीं ह्रूं ओं नमो भगवते ऋषिकेशाय सर्वगुणविशेषैः विलक्षितात्मने आकूतीनां चित्तीनां चेतसां विशेषाणां च अधिपतये षोडशकलाय छन्दोमयाय अन्नमयाय अमृतमयाय सर्वमयाय सहसे बोधसे बलाय कान्ताय कामाय नमस्ते उभयत्र भूयात् श्रियोमृतैस्त्वा ऋषिकेश्वरं स्ततो हि आराध्य लोकेपतिमासतेऽन्यं तासां न ते वै परिपान्त्यपत्यं प्रियं धनायुंषि यदोस्तदन्त्राः स वै पतिस्यात् यतो भयस्भयं समन्ददः पाति भयातुरं जनं स एक एवेतरधा मिथो भयं नैवात्मलाभात् अधिमन्यते परं यातस्य ते पादसरोरुहार्हणं निकामयेत्साखिलकामलम्बटा तदेव रासीप्सितं ईप्सितोर्चितो यद्भग्नयाज्ञा भगवन् प्रतप्यते मत्प्राप्तयेदेशसुरासुरादयस्तप्यन्दुग्रं तप इन्द्रियेदयः ऋते भवत्पादपरायणान् नमां विन्दन्यहं तद्धृदया यतोदित सत्त्वं ममाप्यच्युततीर्णवन्दितं कराम्बुदं यत्पदताय सात्वनां विपर्षिमां लक्ष्म्यवरेण्यमाजया कैश्वरस्यैहितमोहितं विभृति रम्यकेत भगवतः प्रियतमं मात्स्यम् अवताररूपं तद्वर्षपुरुषस्य मनोः प्राक्प्रदर्शितं स इदानीमपि महता भक्तियोगेन आराधयति इदं चोदाहरतीः ॐ नमो भगवते मुख्यतमाय नमस्तत्त्वाय प्राणाय ओदसे सहसे बलाय महामत्स्याय नम इति अन्तर्बहिश्चाखिललोकपालैः अदृष्टरूपो वितरस्युरुस्वनः स ईश्वरस्त्वं इदं वशेन यन्नाम्ना यथा दारुमयीं नरस्त्रियं यं लोकपालाः किल मत्सरद्विराः हित्वा यदन्तोऽपि विदक् समेत्य पातुं न शेखिर्विविधश्चतुष्परः सती सर्वं स्थाणु
यदत्र दृश्यते भवान्युगान्तर्नव ऊर्मिमालिनी क्षोणीमिमामोषधि वीरुधां निधिं मया सहोरुक्रमते दवोदसा तस्मै जगत्प्राणगणात्मने नमः इति हिरण्मयेऽपि भगवान् निवसति कूर्मतुलं बिभ्राणस्तस्य तत्प्रियतमां तनुर्यमासः वर्षपुरुषैः पितृगणाधिपतिः उपधावन्ति मन्त्रमिमं च अनुजपतिः। ॐ नमो भगवते अकूपाराय सर्वसत्त्वगुणविशेषणाय अनुपलक्षितस्थानाय नमो वर्ष्मणे नमो भूम्ने नमो नमो अवस्थानाय नमस्ते यद्रूपमेतन्निजमाय यार्पितम् अर्थस्वरूपं बहुरूपरूपितं संख्यानयस्यास्त्य यथोपलम्भनात् तस्मै नमस्ते अव्यपदेशरूपिणे जरायुधं स्वेददण्डमञ्जोम्भिदं जरातरं देवरणि पितृभूतमैन्द्रियं यौःखं क्षितिः शैलसरित्समुद्रद्वीपग्रहर्क्षेति विधेय एकः यस्मिन्न संख्ये विशेषनामरूपागदासौ कविभिः कल्पितेयं संख्यायया तत्त्वदशः पणीयते तस्मै नमः साङ्ख्यनिदर्शनाय ते इति उत्तरेषु गुरुषु भगवान् यज्ञपुरुषः कृता वराहरूप आस्ते तं तु देवी हैषा भूः सः कुरुभिरस्खलितभक्तियोगेन उपधावति इमां च परमाम् उपनिषदम् आवर्तयतीः। ॐ नमो भगवते मन्त्रतत्त्वलिङ्गाय यज्ञक्रतवे महाध्वरा वयवाय महावृषाय नमः कर्मशुक्लाय त्रियुगाय नमस्ते यस्य स्वरूपं कवयो विपश्चितो गुणेषु दारुष्विजातवेदनं मत्सन्धि मथ्ना मनसा दिरिक्षवो गूढं क्रियार्थैः नमयीरितात्मने द्रव्यक्रियाहे त्वयने च कर्तृभे मायागुणे वस्तु निरीक्षितात्मने अन्वीक्षयाङ्गातिशयात्मबुद्धिमे निरस्तमायागदये नमो नमः करोति विश्वस्थितं यमोदयं यस्येप्सितं नेप्सितमीक्षितुर्गुणैः माया यथा यो भ्रमते तदाश्रयं ग्रावणो नमस्ते गुणकर्मसाक्षिणे प्रमथ्य दैत्यं मृतिवारणं मृतेजो मामृसायादिगदादसूकरः कृत्वा कृतं श्रेणिरगादुदन्वरः क्रीडन्निवेभः परिणतास्मितं विभूमितिः। इति श्रीमद्भागवते महापुराणे पारमंस्यां संहितायां पञ्चमस्कन्धे भुवनकोशवर्णनं नाम अष्टादशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिकाजीवनस्मरणं गोविन्द गोविन्द। श्रीहरये नमः। श्रीर्गोवाच किं पुरुषे वर्षे भगवन्तं आदिपुरुषं लक्ष्मणाकृतं सीताभिरामं रामं तच्चरणसन्निकर्षाविरतः परमभागवतो हनुमान् सह किं पुरुषैः अविरतभक्तिः उपास्तेः आर्ष्टिशेनेन सह गन्धर्वैः अनुगीयमानां परमकल्याणीं भर्तृभगवत्कथां समुपशृणोति स्वयं चेदं गायति। ॐ नमो भगवते उत्तमश्लोकाय नमः आर्यलक्षण शीलव्रताय नमः उपशिक्षितात्मन उपासितलोकाय नमः साधुवादनिकषणाय नमो ब्रह्मण्यदेवाय महापुरुषाय महाराजाय नमः इति। यत्तद्विशुद्धानुभवमात्रमेकं स्वदेतसाध्वस्तगुणं व्यवस्थं प्रत्यक्प्रशान्तं सुधियोपलम्भनं हि अनामरूपं निरहं प्रपद्ये मत्स्यावतारस्त्वमर्त्यचिक्षणं रक्षोवदायैव न केवलं विभोः कुतोऽन्यथा स्यात्र मतस्वात्मनः सीताकृतानि व्यसनानीश्वरस्य न वै स आत्मात्मवतां सुहृत्तमः शक्तस्त्रिलोक्यां भगवान् वासुदेवः नस्तीगतं कस्मलमश्नुमीत न लक्ष्मणं चापि विहातुमर्हति न जन्म नूनं महतो न सौभगं न वाङ्न बुद्धिः नाकृतिस्तोषहेतुः तैर्यद्विधृष्टानपि नो मनोगतः चतार सख्ये बत लक्ष्मणाग्रदः। सुरोऽसुरो वाप्यतवानरो नरः सर्वात्मनाय सुगतज्ञमुत्तमं भजेत रामं मनुजागतिं हरिं य उत्तरानने कोसलाने दिवमिति भारतेऽपि वर्षे भगवान् नरनारायणाख्य आकल्पान्तमुपतितधर्मज्ञानवैराग्यैश्वर्योपशमोपरत आत्मोपलम्भनम् अनुग्रहाय आत्मवतामनुकम्पया तपो व्यक्तगतिः चरतिः। तं भगवान् नारदो वर्णाश्रमवतीभिः भारतीभिः प्रदाभिः भगवत्प्रोक्ताभ्यां सांख्ययोगाभ्यां भगवते अनुभावोपवर्णनं सावर्णे उपदेक्ष्यमान परमभक्तिभावेन उपसरति इदं च अभिगृह्णाति। ॐ नमो भगवते उपशमशीलाय उपरतानात्म्याय नमो किञ्चन वित्ताय ऋषिऋषभाय नरनारायणाय परमहंस परमगुरवे आत्मा रामाधिपतये नमो नम इति। कर्तासर्गादिशयो न विद्यते हन्यते देहगतोऽपि दैहिकैः द्रष्टुर्न दिग्यस्य गुणैः विदुष्यते तस्मै नमो शक्तिविविक्तसाक्षिणे इदं हि योगेश्वरयोगनैपुणं हिरण्यगर्भो भगवान् जगादयत् यदन्तकाले त्वयि निर्गुणे मनो भक्त्या दधीतोज्झित दुष्कलेवरः यतैहिक आमुष्मिक कामलम्पटः सुतेषु दारेषु धनेषु चिन्तयन् शङ्केत विद्वान् कुकुले वरात्ययात् यस्तस्य यत्नः श्रम एव केवलं तन्नः प्रभो त्वं कुकुले वरात्विदां त्वन्माययाहं ममता मधोक्षद भिन्द्यामयेनाशु भयं सुदुर्भिदां विधेहि योगं
त्वयि न स्वभावमिति भारतेऽपि अस्मिन् वर्णे सरिच्चैलाः सन्ति बहवो मलयो मङ्गलप्रस्थो मैनाकः त्रिकूटऋषभकूटकः कोल्लकः सह्यो देवगिरिरश्यमोगः श्रीशैलो वेङ्कटो महेन्द्रो वारिधारो विन्ध्यः शक्तिमान् रक्षगिरिः पारयात्रः द्रोणः चित्रकूटः गोवर्धनः रैवतकः गगुभः नीलः गोकामुक इन्द्रकील कामगिरिरिति च अन्येत शतसहस्रशः शैलास्तेषां नितम्बप्रभवा नदा नद्यश्च सन्त्यसङ्ख्याताः एतासामपो भारत्यः प्रदानामभिरेव पुनन्तीनाम् आत्मना च उपस्पृशन्ति चन्द्रवसा ताम्रपर्णी अवटोदा कृतमाला वैहायसी कावेरी वेणी पयस्विनी शर्करावर्ता तुङ्गभद्रा कृष्णा वेण्या भीमरथी गोदावरी निर्विन्ध्या पयोष्णी तापी रेवा सुरसा नर्मदा चर्मण्वती सिन्धुरन्धा शोणश्च नदौ महानदी वेदस्मृतिः ऋषिकुल्या त्रिसामा कौशिकी मन्दाकिनी यमुना सरस्वती दृढद्वती गोमती सरयू रोधस्वती सप्तवती सुषोमा शतद्रुः चन्द्रभागा मरुद्वृथा वितस्ता असिक्नी विश्वेति महानद्यः अस्मिन्नेव वर्णे पुरुषैः लब्धजन्मभिः शुक्ललोहितकृष्णवर्णेन स्वारब्धेन कर्मणा दिव्यमानुषनारकगतयो बह्व्य आत्मन आनुपूर्येण सर्वाह्येव सर्वेषां विधीयन्ते यथा वर्णविधानम् अपवर्गश्च अपि भवति योऽसौ भगवति सर्वभूतात्मनि अनात्म्ये अनिरुक्ते अनिलयने परमात्मनि वासुदेवे अनन्यनिमित्त भक्तियोगलक्षणो नानागतिनिमित्ता विद्याग्रन्थिरन्धनद्वारेण यदा हि महापुरुषप्रसङ्गः अहो अमीषां किमकारिशोभनं प्रसन्न येषां सुततः स्वयं वरिः यैर्जन्मलब्धं नृषु भारतादिरे मुकुन्ददेवोपैकं स्पृहाहिनः किं दुष्करैः न कृतभिस्तपोव्रतैः दानादिभिर्वाद्युदयेन फल्गुना नयत्र नारायण पादपङ्कजस्मृतिः प्रमुष्टा त्रिशयेन्द्रियोत्सवात् अल्पाय कल्पायुषां स्थानदयात् पुनर्भवात् क्षणायुषां भारतभूतयोवरं क्षणेन मर्त्येन कृतं मनस्विनः सन्न्यस्य संयान्ति अभयं पदं हरेः नयत्र वैकुण्ठ कथा सुधापगान साधवो भागवताः तदाश्रयाः नयत्र यज्ञेशमखामहोत्सवाः सुरेशलोकोऽपि न वै ससेव्यतां प्राप्ता नृडातिं द्विहयेव दन्तवो ज्ञानक्रियाद्रव्यकलापसम्मृतां न वै यतेरण्णपुवनद्भवायते भूजो वनौका इव याति बन्धनं यैः श्रद्धया बर्हिषि भागशो हविः निरुक्तमिष्टं विधिमन्त्रवस्तुतः एकः पृथङ्नामभिः आहुतो मुदा गृह्णाति पूर्णः स्वयम् आशिषां प्रभुः सत्यं दशत्यर्थतमर्चितो नृणां नैवार्थतो यत्पुनरुच्यता यतः स्वयं विधत्ते भजतामनिच्छतामिच्छापि दानं निजपादपल्लवं यदत्रिणः सर्गसुखावशेषितं शिष्टस्य सूक्तस्य गतस्य शोभनं तेनादनाभे स्मृतिमज्जन्मनः स्याद्वर्षे हरिः यद्भजतां शं तनोति श्रीशुकोवाच जम्बूद्वीपस्य राजन्ये उपद्वीपानष्टौ हैक उपदिशन्ते जगदात्मजैः अश्वान्वेषण इमां महीं परितो निखनद्भिः उपकल्पितान् तद्यथा सर्णप्रस्थश्चन्द्रशुक्ल आवर्तनो रमणको मन्दरहरिणः पान्ततन्यः सिंहलोलङ्केति एवं तव भारतोत्तमजम्बूद्वीपवर्ष विभागो यथोपदेशम् उपवर्णित इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे जम्बूद्वीपवर्णनं नाम 19ोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीहरये नमः। श्रीजगोवाच अतः परं प्लक्षादीनां प्रमाणलक्षणसंस्थानतो वर्षविभाग उपवर्ण्यते जम्बूद्वीपोऽयं यावत् प्रमाणविस्तारस्तावता क्षारोदधिना परिवेष्टिता यथा मेरुजत्स्वाख्येन लवणोदधिरपि ततो द्विगुणविशालेन प्लक्षाख्येन परिक्षिप्तो यथा परिका बाह्योपवनेन प्लक्षो जम्बूप्रमाणो द्वीपाख्याकरो हिरण्मय उत्थितो यत्राग्निरुपास्ते सप्तजिह्वाः तस्याधिपतिः प्रियव्रत आत्मजिह्वः स्वं द्वीपं सप्तवर्षाणि विभज्य सप्तवर्षनामभ्य आत्मजेभ्य आकलय्य स्वयम् आत्मयोगेन उपरराम। शिवं यवसं सुभद्रं शान्तं क्षेमम् अमृतम् अभयं इति वर्षाणि तेषु गिरयो नद्यश्च सप्तेवा विज्ञाताः मणिकूटो वज्रकूट इन्द्रसेनो ज्योतिष्माने सुपर्णो हिरण्यष्ठीवो मेघमाल इति सेतुशैलाः अरुणा निर्णाङ्गिरसी सावित्री सुप्रभाता ऋतंभरा सत्यंभरा इति महानद्यः यासां जलोपस्पृशन विधूदरदस्तमसो हंस पतङ्गोर्ध्वायनस्त्याङ्गसंज्ञाः चत्वारो वर्णाः सहस्रायुषो विबुधोपमः सन्दर्शनप्रदर्शनाः स्वर्गद्वारं
त्रय्या विद्यया भगवन्तं त्रयीमयं सूर्यम् आत्मानं यदन्ते रत्नस्य विष्णोरूपं यत्सत्यस्यर्थस्य ब्रह्मणः मृतस्य मृत्योः सूर्यमात्मानममीमहीति प्लक्षादिषु बन्धुतु पुरुषाणामायुरिन्द्रियमोदस्तहो बलं बुद्धिः विक्रम इति च सर्वेषाम् औत्पत्तिकी सिद्ध्यविशेषण वर्तते प्लक्षस्वसमाने इक्षुरसोदेनावृतो यथा तथा द्वीपोऽपि शाल्मलोद्विगणविशालः समानेन सुरादेनावृतः परिवृङ्क्तेः यत्र हवै शाल्मली प्लक्षयामा यस्यां वाव किल निलयमाहुर्भगवतश्छन्दस्तुतः पदत्रिराजस्तदा द्वीपहूतये उपलक्ष्यते तद्वीपाधिपतिः प्रियव्रत आत्मतो यज्ञवाहस्तुतेभ्यस्तप्तभ्यस्तन्नामानि सप्तवर्षाणि व्यभजते सुरोतनं सौमनस्यं रमणकं देववृडं पारिभद्रम् आप्यायनम् अविज्ञातमिति तेषु वर्षात्मजो नद्यश्चतप्त्यैवाभिज्ञाताः सरसदशृङ्गो वामदेवः कुन्दः मुकुन्दः पुष्पवर्षः सहस्रश्रुतिरिति अनुमतिः सिनीवाली सरस्त्री कुः रजनी नन्दाराकेतीः तत्वर्षपुरुषः शुद्धधरवीर्यधर वसुन्धर रेषन्धर संज्ञा भगवन्तं वेदमयं सोमम् आत्मानं वेदेन यदन्ते स्वगोभिः पितृदेवेभ्यो विभदन्य कृष्णशुक्लयोः प्रदानां सर्वासां राजान्धाः सोमो न आस्तिति एवं सुरोदात् बहिस्तद्विगुणः समानेनावृतो घृतोदेन यथा पूर्वः कृतद्वीपो यस्मिन् कुशस्तम्भो देवगतस्तद्वीपाख्याकरोज्जलन इवापरः स्वषष्परोतिषा दिशो विराजयति तद्वीपपतिः प्रविवृतः राजन् हिरण्यरेतानां स्वं द्वीपं सप्तभ्यः सपुत्रेभ्यः यथा भागं विभज्यस्त्वयं तप आदिष्टत वसुधान दृढरुचिनाभिगुप्तस्तुत्यव्रतविविक्तवामदेव नामभ्यः तेषां वर्षेषु सीमा गिरयो नद्यश्चाभिज्ञाताः सप्तैव चक्रश्चतशृङ्गः कपिलः चित्रकूटः देवानीक ऊर्ध्वरोमा द्रविणैति रसकुल्या मधुकुल्या मित्रविन्दा श्रुतविन्दा देवगर्भा गजच्युता मन्त्रमालेतीः यासां पयो विकुशद्वीपोकुशः कुशलकोविदाभियुक्त कुलकसंज्ञा भगवन्तं जातवेदरूपिणं कर्मकौशलेन यजन्ते परस्य ब्रह्मणः साक्षात् जातवेदोऽसि हंस्यमाट् देवानां पुरुषाङ्गानां यज्ञेन पुरुषं यजेति तथा घृतोदात् बहिः क्रौञ्चद्वीपो द्विगुणः स्वमानेन क्षीरोदेन परित उपकृप्तो मृतो यथा कुशद्वीपो घृतोदेन यस्मिन् क्रौञ्चो नाम पर्वतराजो दीपनाम निर्वर्तक आस्ते योऽसौगः प्रहरणोन्मथित नितम्बकुञ्जो क्षीरोदेनादित्यमानो भगवता वरुणेन अभिगुप्तो विभजो बभूव तस्मिन्नपि प्रियव्रतो गतपृष्ठो नामाधिपतिः स्वे द्वीपे वर्षाणि सप्त विभत्यतेषु पुत्रनामसु सप्तरिक्थादान् वर्षपाणे निवेश्य स्वयं भगवान् भगवतः परमकल्याणयशत आत्मभूतस्य हरेः चरणारविन्दम् उपजगाम आमो मधुरुहो मेघवृष्टः सुधामाभ्यादिष्टो लोहितारुणो वनस्पतिरितिगतवृष्टः घृतपृष्ठसुधास्तेषां दत्रत्यानां दिवसमध्यङ्गत एव सदादित्यस्तवति दव्येनाचलं दक्षिणेन करोति यत्रोदेति तस्य हवाव समानसूत्रनिपाते निम्लोतति यत्र क्वदनस्यन्देनाभ्युदते यस्य हैषु समानसूत्रनिपाते प्रस्वापेति तत्र गतं न पश्यन्ति एतं समनपश्येरण्ययिता चैन्द्रियाः पुर्याः प्रतलते बन्धतघटिकाभिः यां यां सपादकोटिद्वयं योजनानां सार्धद्वादशलक्षाणि साधिकानि च उपयातीः एवं ततो वारुणीं सौम्यां मैन्द्रीं च पुनस्तधान्ये च ग्रहाः सोमादयो नक्षत्रैः सह ज्योतिश्चक्रे समभ्युदन्ति सह वा निम्लोदन्ति एवं मुहूर्तेन ततस्त्रिंशल्लक्षयोजनानि अष्टशताधिकानि सौरोरथस्त्रयीमयोऽसो तदर्षु परिवर्तते पुरीषु यस्यैकं चक्रं द्वादशारं नण्येमि तृणाभि संवत्सरात्मकं समावणन्ति तस्याक्षो मेरोः मूर्धनिगतो मानसोत्तरनिगतेतरभागो यत्र प्रोतं प्रविरतरतं तैलयन्त्रचक्रवत् भ्रमन्ने मानसोत्तरभगिनो भ्रमति तस्मिन्नक्षेगितमूलो द्वितीयोक्षस्तुर्यमानेन संमिलस्तैलायन्त्राक्षवध्रुवे कृतो परिभागः रथनीडस्तु 37 रविरथयुगो यत्र हयाश्छन्दो नामानादप्तारुणयोजिता वहन्ति देवमादित्यं पुरस्ताद् सवितुः अरुणः पश्चाश्च नियुक्तः सौत्ये कर्मणि किलास्ते तथा बालकिल्यार्ययोऽङ्गष्टपर्वमात्राः 60 वृतः सूर्यं सुक्तवाकाय नियुक्ताः संस्तुवन्तीः तथान्येतृषयो गन्धर्वात्रदो नागा ग्रामण्यो यादुधाना देवा इवात्यैकैकशो गणाः सप्तदशमासे मासे भगवन्तं सूर्यम् आत्मानं नानानामानं पृथक् नानानामानः पृथक् कर्मविद्वन्द्वच उपासते लक्षोत्तरं सार्ध 9 कोटियोजनपरिमण्डलं भूवलयस्य रक्षणेन सगव्यति
सगव्यूति उत्तरं द्विसहस्रयोजनानि स भुङ्क्ते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे ज्योतिश्चक्रसूर्यरथमण्डलवर्णनं नाम एकविंशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द श्रीहरये नमः। राजोवाच यदेतद्भगवत आदित्यस्य मेरुं ध्रुवं च प्रदक्षिणेन परिक्रामतो राशीनाम् अभिमुखं प्रचलितं च अप्रदक्षिणं भगवत उपवर्णितं ममुष्य वयं कथम् अनुमिमीमिहतीः। सहोवाच यथा कुलालचक्रेण भ्रमता सह भ्रमतां तदाश्रयाणां पिपीलिकादीनां गतिः अन्यैव प्रदेशान्तरेषु उपलभ्यमानत्वात् एवं नक्षत्र राशिभिः उपलक्षितेन कालचक्रेण ध्रुवं मेरुं च प्रदक्षिणेन परिधावत सह परिधावमानानां तदाश्रयाणां सूर्यादीनां ग्रहाणां गतिः अन्यैव नक्षत्रान्तरे राश्यन्तरे च उपलभ्यमानत्वात् स एष भगवान् आदिपुरुष एव साक्षात् नारायणो लोकानां सत्यय आत्मानं तयीमयं कर्म विशुद्धिनिमित्तं कविभिः अपि च वेदेन विज्ञास्यमानो द्वादशदा वर्षगिरजः सप्तैव नद्यश्चाभिख्याताः शुक्लो वर्धमानो बोधन उपबर्हिणो नन्दो नन्दनः सर्वतो भद्र इति अभया अमृतौघा आर्यका तीर्थवती रूपवती पवित्रवती शुक्लेती यासामम्भः पवित्रम् उपयुञ्जमानाः पुरुष ऋषभद्रविण देवक संज्ञावर्ष पुरुष आपोमयं देवमपां पूर्णेन अंजलिना यदन्ते आपः पुरुष वीर्यास्थपुनन्तिर्भूर्भुवस्सुवः तानः पुनीतां विवग्निः स्मृतनामात्माना भुवयितिः। एतेन हि दिवो मण्डलमानं तद्विद उपदिशन्ति यथा द्विजयोः निष्पावदीनां ते अन्तरेण अन्तरिक्षं तदुभयसन्धितं यन्मध्यगतो भगवान् तपतां बधिः तपन आतपेन त्रिलोकीं प्रतपति अवभासयति आत्मभासा स एष उदगैन दक्षिणायन वैषवत संज्ञाभिमान्द्यशीघ्र मानाभिगतिभिः आरोहण अवरोहण समानस्थानेषु यथा सवनम् अभिपद्यमानो मकरादिषु राशिषु अहोरात्राणि दीर्घक्रस्तसमानानि विधत्तेः यदा मेषतुलयोः वर्तते तत् अहोरात्राणि समानानि भवन्ति यदा वृषभादिषु पञ्चचतुरादिषु धरति ददाहान्येव वर्धन्ते ह्रसति च मासि मास्यैकैका घटिका रात्रिषु यदा वृश्चिकादिषु पञ्चसु वर्तते तदाहोरात्राणि विपर्ययानि भवन्ति यावद्दक्षिणायनमहानि वर्धन्ते यावत् उदगयनं रात्रयः एवं नवकोटयैकपञ्चाशल्लक्षणानि योजनानां मानसोत्तरगिरिपर्वतनस्योपदिशन्ति तस्मिन्नैन्द्रीं पुरीं पूर्वस्मान्मेरोः देवधानीं नाम दक्षिणतो यां यां संयमनीं नाम पश्चात् वारुणीं निम्लोतनीं नाम उत्तरतः सौम्यां विभावरीं नाम तासूदय मध्याह्नः तमय निशीथानीति भूतानां प्रवृत्तिनिवृत्तिनिमित्तानि समयविशेषेण मेरोः तदृशं विभज्य षट्सु वसन्तादिषु ऋतुषु यथोपदोषमृदुगुणान् विदधाति तदमेतमिह वृडाः त्रय्या विद्यया वर्णाश्रमाचारान् चारानुपता उच्चावतैः कर्मभिः आम्नातैः योगविधानैश्च श्रद्धया यदन्तोन्दतश्रेयसः समधिगच्छन्ति। अथ च एषा आत्मा लोकानां द्यावा पृथिव्योः अन्तरेण नभो वलयस्य कालचक्रगतो 12 मासान् भुङ्क्ते राशिसंज्ञान् संवत्सरा वयवान् मासः पक्षद्वयं दिवा नक्तं चेत् सपादर्क्ष द्वयमुपदिशन्ति यावता षष्ठमंशं भुञ्जीत स वै ऋतुः इत्युपदिश्यते संवत्सरा वयवः। अथ च यावतार्थेन नभो वीथ्यां प्रतरितं कालमयनमाचक्षते तथाय अथ च यावन्नभो मण्डलं सह द्यावा पृथिव्योः मण्डलाभ्यां कार्त्स्येन सह भुञ्जीत तं कालं संवत्सरं परिवत्सरमिडावत्सरमनुवत्सरं वत्सरमिति भानोः मान्द्ये शीघ्र समगतिभिः समामनन्ति एवं चन्द्रमार्कगभस्तिभ्य उपरिष्टात् लक्षयोजन उपलभ्यमानोऽर्कस्य संवत्सरभुक्तिं वक्षाभ्यां मासभुक्तिं सपादक्षाभ्यां दिनेनैव पक्षभुक्तिमग्रचारी द्रुतधरमगमनो भुङ्क्तेः
अथ चापूर्यमानाभिश्चकलाभिरमराणाम् अक्षीयमानाभिश्चकलाभिः पितॄणां महोरात्राणि पूर्वपक्ष अपरपक्षाभ्यां वितन्वानः सर्वजीवनिभः प्राणो जीवश्चैकमेकं नक्षत्रं 30 मुहूर्तेर्भुङ्क्ते य एष षोडशकलः वृणो भगवान् मनोमयो अन्नमयो अमृतमयो देवपितृमनुष्यभूतपशुपक्षिसरीसृपवीरुधां प्राणाप्यायनशीलत्वात् सर्वमय इति वर्णयन्ति तत उपरिष्टात् 3,00,000 नक्षत्राणि मेरुं दक्षिणेनैव कालायन ईश्वरयोजितानि सः अभिजिताष्टाविंशतिः तत्र उपरिष्टात् वचनात् 2,00,000 उपलभ्यते पुरतः पश्चात् सहैव वाक्यस्य शैघ्यमान्यसाम्याभिः गतिभिः अर्कवत् तरति लोकानां नित्यद अनुकूल एव प्रायेण वर्षयं चारेण अनुमीयते तदवृष्टिविष्टम्ब ग्रहोपशमनः दशनसा बुधो व्याख्यातः तत उपरिष्टात् 2,00,000 बुधः सोमसत उपलभ्यमानप्रायेण शुभकृद्यदार्कात् व्यतिरिच्येत तदावती वाता प्राजाना वृष्ट्यादि भयम् आशंसते तत ऊर्ध्वमङ्गारकोऽपि योजनलक्षद्वितय उपलभ्यमानस्त्रिभिस्त्रिभिः पक्षैकैः एकैकशः राशीने 12 वक्रेण अभिवर्तते प्रायेणाशुभग्रहोघशंसः तत उपरिष्टात् 2,00,000 अन्तर्गतो भगवान् बृहस्पतिः एकैकस्मिन् राशौ परिवत्सरं तरति यदि न वक्रः स्यात् प्रायेण अनुकूलो ब्राह्मणकुलस्य उपरिष्टात् योजननक्षत्रजात् प्रतीयमानः शनैश्चर एकैकस्मिन् राशौ 30 मासान् विलम्बमानः सर्व एवानुपर्येति तावद्भिः अनुवत्सरैः प्रायेण हि सर्वेषाम् अशान्तिकरः तत उत्तरस्मात् 11,00,000 जयेव लोकानां श्रमनुभावयन्तो भगवतो विष्णोः यत्परमं पदं प्रदक्षिणं प्रक्रमन्तीः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे ज्योतिश्चक्रवर्णनो 12ोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द श्रीहरये नमः श्रीगोपात अत तस्मात् परतः 13,00,000 यत्तत् विष्णोः परमं पदम् अभिवदन्ति यत्र महाभागवतो ध्रुव औत्तानपादिः अग्निनेन्द्रेण प्रजापतिना कश्यपेन धर्मेण च समकालयुग्भिः स बहुमानं दक्षिणतः क्रियमान इदानीम् अपि कल्पजीविनामाजीव्य उपास्ते तस्येहानुभाव उपवर्णितः स हि सर्वेषां ज्योतिर्ग्रहाणां ग्रहणक्षत्रादीनाम् अनिमिषेण अव्यक्तरंहसा भगवता कालेन भ्राम्यमाणानां स्थाणुरिवावष्टम्भ ईश्वरेण विहितः शश्वते अवभासते यथा मेढीस्तम्भ आक्रमणपशवः संयोजिताः त्रिभिस्त्रिभिः स वनैः यथा स्थानं मण्डलानि चरन्ति एवं भगना ग्रहादय एतस्मिन् अन्तर्बहिर्योगेन कालचक्र आयोजिता ध्रुवमेवावलम्ब्य वायुनो दीर्यमानो आकल्पान्तं चङ्क्रमन्ति नभसि यथा मेघाः शेनादयो वायुवशाः कर्मसारथयः परिवर्तन्ते एवं ज्योतिर्गणाः प्रगतिवृढसंयोग अनुगृहीताः कर्मनिर्मितगतयो भुवि न पतन्ति कैचनैतज्योतिरनीकं शिशुमारः संस्थानेन भगवतो वासुदेवस्य योगधारणायाम् अनुवर्णयन्तीः यस्यापुच्छाग्रे वाक्शिरसः कुण्डलीभूतदेहस्य ध्रुव उपकल्पितस्तस्य लाङ्गूले प्रजापतिः अग्निरिन्द्रो धर्म इति पुच्छमूले धाता विधाता च कट्यां सप्तर्षयः तस्य दक्षिणावर्तकुण्डलीभूतशरीरस्य यान्युदगयनानि दक्षिणपार्श्वे तु नक्षत्राणि उपकल्पयन्ति दक्षिणायनानि च सव्ये यथा जषमानस्य कुण्डला भोगसन्निवेशस्य पार्श्वयोः उभयोः अपि अवयवाः समसङ्ख्या भवन्ति पृष्ठे त्वजवीथि आकाशगङ्गाचोदरतः पुनर्वसु पुष्प्यौ दक्षिणवामयोः शोन्या आर्द्रा आश्लेषे च दक्षिणवामयोः पश्चिमयोः पादयोः अभिजिते उत्तराषाढे दक्षिणवामयोः नासिकयोः यथा संख्यं श्रवणपूर्वाषाढे दक्षिणवामयोः लोचनयोः धनिष्ठा मूलं च दक्षिणवामयोः कर्णयोः मघादीनि 8 नक्षत्राणि दक्षिणायनानि वामपार्श्ववङ्घ्रिषु इन्द्रीत तथैव मृगशीर्षादि उदगयनानि दक्षिणपार्श्ववङ्घ्रिषु प्रयुञ्जीत
शतपिषात् ज्येष्ठे सन्ध्ययोः दक्षिणवामयोऽन्यसेत् उत्तराहनावकस्थिरधराहणो यमो मुखेषुत अङ्गारकः शनैश्चर उपस्थे बृहस्पतिः ककुदी वक्षस्यादित्यो हृदये नारायणो मनसि चन्द्रो नाभ्यामुशनास्तनयोः अश्विनौ बुधः प्राणापानयोः राहुगले केतवः सर्वाङ्गेषु रोमसु सर्वे तारागणाः एतदहैव भगवतो विष्णोः सर्वदेवतामयं रूपं हरः सन्ध्यायां प्रायतो वाक्यतो निरीक्षमाण उपदिते ज्योतिर्लोकाय कालाय अनायनु अमीषां पतये महापुरुषाय अभिधिज्ञाय मैतीः गृहक्षतारामयमादिदैविकं पापापहं मन्त्रकृतां त्रिकालं नमस्यतः स्मरतो वा त्रिकालं नश्येतत्कालजमाशु पापम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे शिशुमारसंस्थावर्णनं नाम त्रयोविंशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिकाजीवनस्मरणं गोविन्द। श्रीहरये नमः। शीर्षकोवाच अधस्तात् सवितुर्योजनायुते स्वद्भानुनक्षत्रवच्चरतीत्येके योऽसौ अमरत्वं गृहत्वं च अलभत भगवदनुकम्पया स्वयमसुरापसदः सैंहिके यो हि अतदर्घस्य तस्य नाता तदन्मकर्माणि च उपरिष्टात् वक्ष्यामः। यतदस्तरणेर्मण्डलं प्रतपदः तद्विस्तरतो योजनायुतमाचक्षते 12,000 धोमस्य 13,000 राहोर्यः पर्वणि तद्व्यवधानकृद्वैरानुबन्धः सूर्या चन्द्रमसा अभिधावतीः तन्निशम्यो भयत्रापि भगवतः रक्षणाय प्रयुक्तं सुदर्शनं नाम भागवतं दयितं अस्त्रं तत्तेजसा दुर्विषहं मुहुः परिवर्तमानम् अभ्यवस्थितो मुहूर्तमुद्विजमानश्चकितहृदय आरादेव निवर्तते तत् उपरागमिति वदन्ति लोकाः। ततोधस्तात् सिद्धचारणविद्याधराणां सदनानि तावन्मात्रयेव ततोधस्तात् यक्षरक्षपिशाचप्रेतभूतगणानां विहारादिरमन्तरिक्षं यावद्वायुः प्रमाति यावन्मेघा उपलभ्यन्ते ततोधस्तात् शतयोजनान्तरीयं पृथिवी यावद्धंसभाषस्येन सुपर्णादयः पदत्रिप्रवरा उत्पतन्तीति उपवर्णितं भूमेः यथा सन्निवेशावस्थानमवनेशप्यध्यस्तात् सप्तभूविवरा एकैकशो योजनायुत अन्तरेण आयाम विस्तरेण उपकृत्ता अतलं वितलं सुतलं तलातलं महातलं रसातलं पातालमितिः एतेषु विलस्वर्गेषु स्वर्गादपि अधिककामभोगैः शर्यानन्दभूतिविभूतिभिः सुतमर्दभवनोद्याना क्रीडाविहारेषु दैत्यदानवक्रा दैनवकाद्रवेया नित्यप्रमुदिता अनुरक्तकलत्रावत्यबन्धु सुहृदनुचरा गृहपतै ईश्वराद् अपि अप्रतिहतकामा मायाविनोदानि वसन्ति येषु महाराजमयेन मायाविना विनिर्मिताः पुरो नानामणिप्रवरप्रवेकविरचितविचित्रभवनप्राकारगोपुरसभा चैत्यदद्वार चत्वरायतनादिभिः नागासुर मिथुनपारावतशुकसारिका कीर्णकृत्रिमभूमिविवशे समलङ्कृताः चकासतीः उद्यानानि चातदनाम्न इन्द्रियानन्दिभिः कुसुमफलस्तबक सुभग किसलय अवनत रुचिर विटप विटपीनां लताङ्गालिङ्गितानां श्रीभिः समिथुन विविध विहङ्गम जल जलपूर्णानां झटकुल्लोल्लङ्घनक्षुभित नीरद कुमुद कुवलय कल्हार नीलोत्पल लोहित शतपत्रादिवनेषु कृतनिकेतनानाम् एकविहाराकुलमधुरविविधस्वनादिभिः इन्द्रियोत्सवैः अमरलोक श्रियमतिशयितानि यत्र हवावनभयमहोरात्रादिभिः कालविभागैः उपलक्ष्यते यत्र हि महाहि प्रवरसे शिरोमणयः सर्वं तमः प्रबादन्ते न वा एतेषु वसतां दिवि ओषधिरसरसायन अन्नपानस्थानादिभिः आधयो व्याधयो बलीपलितधरादयश्च देहवैवर्ण्य दौर्गन्ध्य स्वेदक्लमग्लानिरिति वयोवस्थाश्च भवन्तीः न हि तेषां कल्याणानां प्रभवति कुतश्चन मृत्युः विना भगवतः तेजसः चक्रापदेशात् यस्मिन् प्रविष्टे सुरवधूनां प्रायः पुंसवनानि भयादेव स्रवन्ति वदन्ति अधातले मयपुत्रो सुरोबलो निवसति येन हवा इह दृष्टाः षण्णवतिः मायाः काश्चनात्यापि मायाविनो धारयन्ति यस्य दृम्भमानस्य मुखतः त्रयस्त्रीगणा उदपत्यन्दस्वैरण्यः कामिन्यः पुंसल्यैतया वै विलायनं प्रविष्टं पुरुषं रसेन हाटकाख्येन साधयित्वा स्वविलासावलोकनानुरागस्मित संलापोपगूहनादिभिः स्वैरं किल रमयन्ति यस्मिन्नुपयुक्ते पुरुष ईश्वरोऽहं सिद्धोऽहम् इति अयुतमहागजबलम् आत्मानम् अभिमन्यमानः
कथते मदान्ध इव ततोधस्तात् वितरे हरो भगवान् हाटकेश्वरः सुपार्षदभूतगणावृतः प्रजापति सर्गो ब्रह्मणाय भवो भवान्यासः मिथुनीभूत आस्तेद प्रवृत्ता सरित्प्रवरा हाटकी नाम भव्योः वीर्येण यत्र चित्रभानुर्मातरिश्चना समिध्यमान ओदसा पिबति तन्निष्ठ्यूतं हाटकाख्यं सुवर्णं भूषणेन सुरेन्द्रावरोधेषु पुरुषाः सह पुरुषीभिः धारयन्तीः ततोधस्तात् सुतले उदारश्रवाः पुण्यश्लोकः विरोचनात्मजो बलिः भगवतो महेन्द्रस्य प्रियं जिकीर्णमानेनादितो भूत्वा वटु वामनरूपेण वराक्षिप्तलोकत्रयो भगवते अनुकम्पयैव पुनः प्रवेशित इन्द्रादिषु अविद्यमानया सुतमर्थया श्रिया विदिष्टस्वर्धेन स्वधर्मेण आराधयन् तमेव भगवन्तम् आराधनीयम् अपगत आस्ते धुनापीः नो एवैतत् साक्षात्कारो भूमिदानस्ते यत्तद्भगवति अशेषदेवनिकायानां जीवभूतात्मभूते परमात्मनि वासुदेवे तीर्थतमे पात्र उपपन्ने परया श्रद्धया परमादर समाहितमनसा सम्प्रतिपादितस्य साक्षात् अपवर्गद्वारस्य यद्बिलनिलयैश्वर्यम् यस्य हवावक्षुतपतनप्रस्खलनादिषु विवशः सकृत् नामाभिगृह्णन् वृषः कर्मबन्धनं मन्दसा विधनोति यस्य हैव प्रतिबाधनं मुमुक्षवोऽन्यथैवोपलभन्ते तद्भक्तानाम् आत्मवतां सर्वेषाम् आत्मनि आत्मद आत्मतयैव न वै भगवान् नूनममुष्यानुजग्राह यदुत पुनः आत्मानुस्मृतिमोषणं मायामय भोगैश्वर्यम् एवातनुतेतीः यत्तद्भगवदानधिगतान्योपायेन याज्ञाच्छलेन उपहृतस्व शरीरावयेषु वरुणपाशैस्स संवृतिमुक्तो गिरिधर्यां च अपविद्ध इति होवाच नूनं बतायं भगवान् अर्थेषु न निष्णातो योऽसाविन्द्रो यस्य त्रिवो मन्त्राय वृत एकान्ततो बृहस्पतिस्तम् अतिहाय यमुपेन्द्रेणाम् आत्मानमयाचतात्मनश्चाज आजिरो नो एव दत्तास्यमतिगम्भीर वयतः कालस्य मन्वन्तरपरिवृत्तं कियल्लोकत्रयमिदम् यस्यानुदास्यमेवास्मत्पितामहः किल वव्रेण तस्वपितृं यदुता कुतो भयं पदं दीयमानं भगवतः परमिति भगवतो परते खलु स्वपितरि तस्य महानुभावस्यानुपदं वर्जितकृशायः को वास्मत्पितः परिहीन भगवत् अनुग्रह उपजिगमिषतीतिः तस्यानुतरितमुपरिष्टाद् विस्तरिष्यते स्य भगवान् स्वयमखिलजगद्गुरुः नारायणः द्वारिगदापाणिः अवतिष्ठते निजधनानुकम्पितहृदयो येन अङ्गुष्ठेन पदादशाकन्धरो योजनायुतायुतं दिग्विजय उच्चाटितः ततोधस्तात् तलातले मयो नाम दानवेन्द्रस्त्रिपुराधिपतिः भगवता पुरारिणां त्रिलोकीशम् चिकीर्णुना निर्दग्ध स्वपुरत्रयस्तत्प्रसादात् लब्धपदो मायाविनामाचार्यो महादेवेन परिरक्षितो विगतसुदर्शनभयो महीयतेः ततोधस्तान् महातले काद्रवेयानां सर्पानां नैकशिरसां क्रोधवशो नाम गणः गुहकतक्षककालीयसुषेणादिप्रधाना महाभोगवन्तः पतत्रिराजाधिपतेः पुरुषवाहात् अनवरतमुद्विदमानाः सकलत्रापत्यसुहृत्कुटुम्ब सङ्गेन क्वचित् प्रमत्ता विहरन्तीः ततोधस्तात् रसातले दैतेयो दानवाः पणयो नाम निपातकवचाः कालेयो हिरण्यपुरवासिन इति विबुधप्रत्यनीका उत्पत्त्या महोदसो महासाहसिनो भगवतः सकललोकानुभावस्य हरेरेव ते तदा प्रतिहतबलावलेपा विलेशया इव वसन्ति ये वै सर्वयेन्द्रधूत्या वाग्भे मन्त्रवर्णाभिः इन्द्रात् बिभ्यतीः ततोधस्तात् पाताले नागलोकपतयो वासुकिप्रमुखाः शङ्खकुलिकमहाशङ्खश्वेतधनन्दय धृतराष्ट्रशङ्खचूड कम्बलाश्वदर देवदत्तादयो महाभोगिनो महामर्डानि वसन्ति येषामुहवै पञ्चसप्तदशशतसहस्रशीर्षाणां फनासु विरचिता महामणयो रोतिष्णवः पातालविवरतिमिरनिकरं स्वरोतिषा विधमन्तीः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे राह्वादिस्थिति बिलस्वर्गमर्यादानिरूपणं नाम चतुर्विंशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिकाजीवनस्मरणं गोविन्द श्रीहरये नमः। श्रीशुकोवाच तस्य मूलदेशे त्रिंशद्योजनसहस्रान्तर आस्ते यावीकला भगवतस्तामसी समाख्यातानन्त इति सात्वतीया दष्टदिश्ययोः सङ्कर्षण
सङ्कर्षणम् अहमिति अभिमानलक्षणं यं सङ्कर्षणमित्याचक्षते यस्येदं क्षितिमण्डलं भगवतोऽनन्तमूर्तेः सहस्रजरद एकस्मिन्नेव शीर्षणे ध्रियमानं सिद्धार्थैव लक्ष्यते यस्य वा इदं कालेन उपसन्धिहेर्हृदोमर्षविरचितरुचिरभ्रमद्भ्रुवोरन्तरेण साङ्कर्षणो नाम रुद्र एकादश व्यूहस्त्यक्षस्त्रिशिखं शूलमुत्तम्भयन् उदतिष्ठत् यस्याङ्घ्रि कमलयुगलारुणविशदनखमणिषण्डमण्डलेषु अहिपतयः सह सात्वदृषभैः एकान्तभक्तियोगस्ववदनानि परिस्फुरत्कुण्डलप्रभामण्डित गण्डलस्थलानि अतिमनोहराणि प्रमुदितमनतः खलु विलोकयन्ती यस्ति हिमनागराजकुमार्य आजर आशासानाश्चार्वङ्गवलय विलसित विशद विपुलधवलसुभग रुचिरर्भुजरजतस्तम्भेषु गुरुचन्दन कुङ्कुम पङ्कानुलेपानावलिं प्रणमानाः तद अभिमर्शनोन्मतित हृदय मकरध्वजावेश रुचिरललितस्मिताः तदनुराग मदमुदित मदविघूर्णित अरुण करुणावलोकनयन वदनारविन्दं सव्रीडं किल विलोकयन्तीः स एव भगवान् अनन्तोऽनन्तगुणार्णव आदिदेव उपसंहृतामृतरोषवेगो लोकानां सस्तय आस्ते ध्यायमानः सुरासुरोरगसिद्धगन्धर्व विद्याधरमुनिगणैः अनवरतमुदित विगत विक्वललोचनस्तुलितमुखरिकामृतस्वपार्षद विबुधयूथपतीन परिम्लानराग अनवतुलसिकामोदमध्वासवेन मात्यन्ने मधुकरं रातमधुर्गीतश्रियं वैजयन्तीं स्वामनमालां नीलवासा एककुण्डलो हलककुदिकितसुभग सुन्दरभुजो भगवान् माहेन्द्रो वारणेन्द्र इव काञ्चनीं गक्षामुदारशीलो बिभर्तीः ययेष एव मनुश्रुतो ध्यायमानो मुमुक्षूणाम् अनादि कालकर्म वासनाकृतमविद्यामयं हृदयग्रन्थिं सत्तरदस्तमोमयम् अन्तर्हृदयं गत आशु निर्भिनत्ति तस्यानुभावान् भगवान् स्वायम्भुवो नारदः सह तुम्बुरुणा सभायां ब्रह्मणः संश्लोकयामास उत्पत्तिस्थितिलय हेतवोश्च कल्पाः सत्त्वाद्या प्रगतिगुणा यदीक्षया सन्ने यद्रूपं ध्रुवमगदं यदेकम् आत्मन्ने नानाधातु यतमुहवेद तस्य वर्त्ममूर्तिं न परकृपया बभार तत्त्वं संशुद्धं सदसिदं विभाति तत्र यल्लीलामृगपतिरादतेन वद्या मादातुं स्वदनमां स्युदारवीर्यः यन्नामश्रुतमनुकीर्तयेत् अकस्मात् आर्तो वा यदि भद्रः प्रलम्भमानाद्वा हन्त्यं हा सपदि नृणामशेषमन्यं कंसेषात् भगवत आश्रयेन् मुमुक्षुः मूर्धनि अर्पितमनुवत्सहस्रमूर्ध्नो भूगोलं स गिरिसरित्समुद्रतत्त्वम् आनन्त्यात् अनिमितविक्रमस्य भूम्नः को वीर्याणि अधिगणयेत् सहस्रजिह्वः एवं प्रभावो भगवान् अनन्तः दुरन्तवीर्योर्गुणानुभावः मूले रसायाः स्थित आत्मतन्त्रो यो लीलयोक्ष्मां हृदये बिभर्ति एता ह्येवेहनपि उपगन्तव्या गतयो यथा कर्म विनिर्मितो यथोपदेशम् अनुवर्णिताः कामान् कामयमानैः एतावतीर्हि राजन्ये पुंसः प्रवृत्तिलक्षणस्य धर्मस्य विपाकगते उच्चावचा विसदृशा यथा प्रश्नं च याचख्ये किमन्यत् कथयामयितीः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे भूविवरविधि उपवर्णनं नाम पञ्चविंशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। அஞ்சாவது ஸ்கந்தம் கடைசி அத்தியாயம் பாராயணம் 26வது அத்தியாயம் நரகலோகவர்ணனை வர்ணிக்கிறது. श्रीहरये नमः। राजोवाच महर्षये तद्वैचित्र्यं लोकस्य कथमिति ऋषिर्वाच त्रिगुणत्वात् कर्तुः श्रद्धया कर्मगतयः पृथग्विधाः सर्वा एव सर्वस्य तारतम्येन भवन्ति अथेदानीं प्रतिषिद्धलक्षणस्याधर्मस्तु तदैव कर्तुः श्रद्धाया वैसादश्चात् कर्मफलं विसदृशं भवति याह्यनाद्य विद्ययागतकामानां तत्परिणामलक्षणाः सतयः सहस्रशः प्रवृत्ताः तासां भ्रातुर्येण अनुवर्णयिष्यामः। राजोवाच नरकानाम भगवन् किं देशविशेष अथवा बहिस्त्रिलोक्या आहोस्विति अन्तराल इति। ऋषिरुवाच अन्तराल एव त्रिगत्यास्तु दिशि दक्षिणस्यामधस्तात् भूमेः उपरिष्टात् जलात् यस्यामग्निष्वात्तादयः पितृगणादिशि स्वानां गोत्राणां परमेण समाधिना सत्या एवाजर आशासाना निवसन्तीः। यत्र हवाव भगवान् पितृराजः वैवस्तुतः स्वविषयं प्रापितेषु स्वपुरुषैः जन्तुषु सम्परेतेषु यथा कर्मावद्यं दोषं एवानुलङ्घित भगवत्शासनः स गणोदमं धारयतीः। तत्र एके नरकान् 21 गणयन्ति यत तांस्ते राजन् नामरूपलक्षणतः अनुक्रमिष्यामः।
तामिस्रः अन्धतामिस्रः रौरवः महारौरवः कुम्भीपाकः कालसूत्रम् असिपत्रवनं सूकरमुखम् अन्धकूपः कृमिभोदनः सन्दंशः तप्तसूर्मिः भद्रकण्टकशाल्मली वैतरणी पूयोदः प्राणरोधः विशसनं लालाभक्षः सारमेयादनमपि चिरयः पानमिति किञ्चक्षारकर्दमो रक्षो गणभोजनः शूलप्रोतः दन्दशूकः अवटनिरोधनः पर्यावर्तनः सूचीमुखम् इति 28 नरकाः विविधयातना भूमयः तत्र यस्तवरवित्तापत्यकरत्नान्यपहरति स हि कालपाशबद्धो यमपुरुषैः अतिभयानकैः तामिस्त्रे नरके बलान्निपात्यते अनशनानुदपानदण्डताडनसन्तर्जनादिभिः यातनादिभिः यात्यमानो दन्तुः यत्र कश्मलमासादित एकदेव मूर्च्छाम् उपयाति तामिस्त्रप्रायेः एवमेव अन्धतामिस्त्रेयस्तु वञ्चयित्वा पुरुषम् दारादीने उपयुङ्क्ते यत्र शरीरे निपात्यमानो यातनास्थो वेदनया नष्टमतिः नष्टदृष्टिश्च भवति यथा वनस्पतिः वृश्यमानमूलस्तस्मात् अन्धतामिस्त्रं तमुपदिशन्ति यस्तिह भावयेतदहमिति ममेदमिति भूतद्रोहेण केवलं स्वकुटुम्बमेवानुदिनं प्रपुष्णाति स ददिह विहाय स्वयमेव तद् अशुभेन रौरवे निपततीः येद्विहयते वाम्ना विहिंसिता दन्तवः परत्रयमयातनामुपगतं त एव रुरवो भूत्वा तथा तमेव विहिंसन्ति तस्मात् रौरवमित्याहुः उरुरिति सर्पाति अतिक्रूरमित्येव आहुः एवमेव महारौरवो यत्र निबदिनं मृडं ग्रव्यादा नाम रुरवस्तं ग्रव्येन घातयन्ति यः केवलं देहम्बरः यस्त्रिह वा उग्रः पशून् पक्षिणो वा प्राणत उपरन्धयति तमपगरुणं मृडादैः अपि विगरहितममुत्र यमानुचराः कुम्भीपाके तप्ततैले उपरन्धयन्ति यस्त्रिह विद्रविप्रब्रह्मदृक्सकालसूत्रसंज्ञके नरके अयुतयोधनपरिमण्डले ताम्रमये तप्तकले उपर्यधस्तात् अग्न्यर्काभ्याम् अतिदप्यमाने अभिनिवेशितः क्षुत्पिपासाभ्यां ददक्यमानान्तर्बहिः शरीर आस्ते शेते चेष्टते अवतिष्ठति परिधावति यावन्ति वशलोमानि तावद्दर्शहस्राणि यस्तिह वैनितवेदपदादनः प्रत्यपगतपाखण्डं च उपगतं तमसि पुत्रवनं प्रवेश्य गजया प्रहरन्ति तत्र हासाविदत्ततो धावमान उभयतो धारैः ताल वनासि पत्रैः छिद्यमान सर्वाङ्गो हा हतोऽस्मीति परमया वेदनया मूर्छितः पदे पदे निपतति स्वधर्मः पाखण्ड अनुगतं फलं भुङ्क्ते यस्त्विह वै राजा राजपुरुषो वा दण्ड्ये दण्डं प्रणयति ब्राह्मणे वा शरीरदण्डं स पापीयानि नरके मुत्रसूकरमुखे निपतिति दात्रादिबलैः विनिष्पिष्यमाना वयवो यथैवेः क्षुकण्ड आर्तस्वरेण स्तनयन्ने कतिन्मूर्च्छितः कश्मलम् उपगतो यथैवेहादिष्टदोषा उपरुद्धाः यस्त्विह वै भूतानाम् ईश्वरोपकल्पितवृत्तीनाम् अविविक्तपरव्यधानां स्वयं पुरुष उपकल्पितवृत्तिः विविक्तपरव्यतो व्यथा मातरति स परत्र अन्धकूपे तत् अभिद्रोहेण निपति तत्र हासोतिः जन्तुभिः पशुमृगपक्षि सरीतृपैः मशकयूकामत्गुण मक्षिकादिभिः एके च विद्रुग्धास्तैः सर्वतः अभिदृह्यमानः तमसि विहेतनिद्रा निर्वृतिः अलब्धावस्थानः परिक्रामति यथा कुशरीरे जीवः यस्त्विह वासं विभद्याः स्नाति यत्किञ्चनोपनत निर्मित तपञ्च यज्ञो वायसंस्तुतः स परत्र कृमिभोदने नरकाधमे निपति तत्र शतसहस्रयोजने कृमिकुण्डे कृमिभूतः स्वयं कृमिभिरेव भक्ष्यमानः कृमिभोदनः यावत् अप्रहूतोद अवयातयते यस्त्विह वै स्तेयेन बलात्वा हिरण्यरत्नादीनि ब्राह्मणस्य पापहरति अन्यस्यौ अनापदि पुरुष तममुत्र राजन् यमपुरुषो अयस्मयैः अग्निपिण्डैः संदंशैः स्वति निष्कुशन्तीः यस्त्विह वा अगम्यां श्रीगम्यं वा पुरुषं योषति अपि गच्छति तावमुत्रगशया ताडयन्त दिग्मया सूर्म्या लोहमय्या पुरुषम् आलिङ्गयति श्रियं च पुरुषरूपया सूर्म्याः यस्त्विह वै सर्वाभिगमस्तममुत्रण्डे वर्तमानं मत्रकण्डकशाल्मली निष्कर्षन्ति यस्त्विह वै राधन्या राधपुरुषा वा अपाखण्डा धर्मसेतून् भिन्दन्ति ते सम्परेत्य वैतरण्यां निपतन्ति भिन्नमर्यादाः तस्यां निरपरीका भूतायां नद्यां यादोगणैः इतस्ततः वक्ष्यमाना आत्मना नैवेद्यमानाः वियुज्यमानाश्च असुभिः उह्यमानाः
स्वाघेन कर्मपाकमनुस्मरन्तो विन्मूत्रपूयशोणीत केशनखास्ति मेदो मांसवसा वाहिन्यामुपतप्यन्ते येत्विहमे वृषणीभृतयो नष्टशौच आचारनियमाः त्यक्तलज्जाः पशुचर्यां चरन्ति ते च अपि प्रेत्य पूय विन्मूत्रश्लेष्म मलापूर्णान्नमेव निपतन्ति तदेव अतिबीभत्सितम् अश्नन्ति येत्विहवैश्वगद्भदपतयो ब्राह्मणादयो मृगया विहार अतीर्थे च मृगान् निघ्नन्ति तानपि सम्परेतान् लक्ष्यभूतान् यमपुरुषाः इषुभिर्विध्यन्ति येत्विहवे दाम्भिकादम्भयज्ञेषु पशून् विशदन्ति तानमुष्मिन् लोके वैशसे नरके पतितान् निरयवतयो यातयित्वा विशदन्ति यस्विहवै सवर्णां भार्यां द्विजो रेतः पाजयति काममोहितः तं पापकृतम् अमुत्र रेतः कुल्यायां पातयित्वा रेतः सम्पाययन्ति येत्विहवेदस्य भोग्यदागरदः ग्रामान् सार्थान् वा विलुम्पन्ति राजानो राजभटा वा तांश्चाभिः परेत्येमदूता वज्रदंष्ट्राः श्वानः 720 सरभसं खादन्ति यस्विहवा अनृतं वदति साक्ष्ये द्रव्यविनिमये दाने वा कथञ्चित् स वै प्रेत्य नरके वीचिमत्यतः शिरा निरवकाशे योजनशतोच्छायात् गिरिमूर्ध्नः सम्पाद्यते यत्र जलमिव स्थलमश्मपृष्ठमवभासते तद् अवीचीमत् तिलशो विशीर्यमानशरीरोऽनं म्रियमाणः पुनः आरोपितो निपतति यस्य हवे विप्रो राजन्यो वैश्यो वा सोमवीदस्तत्कलत्रं वा सुरां रथस्थोऽपि वा पिबति प्रमादतः तेषां निरयं नीतानां पुरसि पदाक्रम्यास्ये वह्निना द्रवमानं कार्ष्णायसं निषिञ्चन्ति अतदयस्विह वा आत्मसम्भावनेन स्वयमधमो जन्मतपो विद्यातारवर्णाश्रमवतो वरीयसो न बहुमन्येत समृतिक एव स्मृत्वा क्षारकर्तमे निगर्ये निपातितो दुरन्ता यातना ह्यश्नुते येत्विहवै पुरुषाः वृषमेतेन यदन्ते याश्चत्र्यो न पशून् खादन्ति तां सदेव शवनिहतायव सदने यातयन्तो रक्षो गणाः सौनिका इव स्वधिति नावदाया दृक्पिबन्ति नृत्यन्ति च गायन्ति च हृष्यमाना यतेह पुरुषादाः येत्विहवानागतोरण्ये ग्रामे वा वैश्रम्भकैः उपसृतान् उपविश्रम्य जिति विषून् शूलसूत्रादिषु उपप्रोतान् क्रीडनकतया यातयन्ति देविद प्रेत्ययमयातनासु शूलादिषु प्रोतात्मनः क्षुत्पृभ्यां च अभिहताः कङ्कवटादिभिश्चेतस्तिक्म तुण्डैः आह्यमाना आत्मशमलं स्मरन्ति येत्विहवै भूतानि उद्वेदयन्ति नरावल्पनस्वभावा यथा दन्तशूकाः स्वेपि तेऽपि प्रेत्य नरके दन्तशूकाख्ये निपतन्ति यत्र निपतन्तशूकाः पञ्चमुखाः सप्तमुखाः उपसत्य ग्रसन्ति यथा विलेशयान् येत्विहवान्धावटकुसूलगुहादिषु भूतानि निरुन्धन्ति तथा मुत्रदेषु एवोपवेश्य सकरेण वह्निना धूमेन निरुन्धन्ति यस्वेव अतिथीन् अभ्यागतान् वा गृहपति असकृते उपगतमन्युः दिदक्षरिव पापेन चक्षुरा निरीक्षते तस्य च अपि निरये पापदिष्टेः अक्षिणीवत्रदण्डा गृध्राः कङ्गकाकवटादयः प्रहस्योरु बलात् उत्पाटयन्ति यस्त्विहव आड्याभिमतिरहत्कृतिभिः तिर्यक्प्रेक्षणः सर्वतोऽपि विशङ्कीयर्थ येनाश चिन्तया परिजुष्यमान हृदयवदनो निर्वतिमनवगतो गृह इवार्थमपि रक्षति च स चापि प्रेत्य तदुत्पादनोत्कर्षणसंरक्षणशमलग्रहः सूचीमुखे नरके निपतति यत्र वित्तग्रहं वापवृणं धर्मराजवृषा वाजका इव सर्वतोऽङ्गेषु सूत्रैः परिवयन्ति एवं विजानरकायमालये सन्ति ततः सहस्रशः तेषु सर्वेषु सर्व एव धर्मवर्तिनो ये केचित् होदितानुदिताश्चावनिपते पर्यायेन विशन्ति तथैव धर्मानुवर्तिन इतरत्र इह तु पुनर्भवेत् उभयशेषाभ्यां निविशन्ति निवृत्तिलक्षणमार्ग आदामेव व्याख्यातः एतावानेवाण्डकोशो यश्चतुर्दशदा पुराणेषु विकल्पित उपगीयते यत्तद्भगवतो नारायणस्य साक्षात् महापुरुषस्य स्थविष्टं रूपम् आत्ममायागुणम् आदृतः पठति शृणोति श्रावयति स उपगेयं भगवतः परमात्मनो ग्राह्यमपि श्रद्धा भक्ति विशुद्धबुद्धिर्वेदः श्रुत्वा स्थूलं तथा सूक्ष्मं रूपं भगवतो यदि स्थूले निर्जितम् आत्मानं शनैः सूक्ष्मं धिया नयेदिति भूद्वीपवर्षसरिदत्रिणभः समुद्र
पातालदिङ्नरकभागनलोकसंस्था गीतामया तव नृपाद्भुतमीश्वरस्य स्थूलं वपुः सकलजीवनिकाय धाम इति श्रीमद्भागवते महापुराणे वैयासत्यामष्टादशाहस्यां वारवंस्यां संहितायां पञ्चमस्कन्धे नरकलोकवर्णनं नाम षट्विंशोऽध्यायः पञ्चमस्कन्धः समाप्तः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।